श्रीनृसिंहस्तुतिः। प्रह्लाद उवाच। ब्रह्मादयः सुरगणामुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसाम् प्रवाहैः नाराधितुम् पुरगुणैरधुनापि पिप्रुः किम् तोष्टुमर्हति स मे हरिरुग्रजातेः। मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोष भगवान् गजयूथपाय। विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचम् मन्ये तदर्पितमनोवचने हितार्थप्राणम् पुनाति सकुलम् न तु भूरिमानः। नैवात्मनः प्रभुरयम् निजलाभपूर्णो मानम् जनादविदुषः करुणो वृणीते। यद्यज्जनो भगवते विदधीतमानम् तच्छात्मने प्रतिमुखस्य यथा मुखश्रीः। तस्मादहम् विगतविक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम्। नीचो जयागुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन। सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः। क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितम् भगवतो रुचिरावतारैः। तद्यच्छ मन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या। लोकाश्च निर्वृतिमिताः प्रतियन्ति सर्वे रूपम् नृसिंहविभयाय जनाः स्मरन्ति। नाहम् बिभेम्यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रात्। आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णान्निह्रादभीतदिगिभादरिभिन्नखाग्रात्। त्रस्तोऽस्म्यहम् कृपणवत्सलदुःसहोग्रः संसारचक्रकदनाद्ग्रसताम् प्रणीतः। बद्धस्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलम् प्रीतोपवर्गमरणम् ह्वयसे कदा नु। यस्मात् प्रिया प्रियवियोगसयोगजन्मः शोकाग्निना सकलयोनिषु दह्यमानः। दुःखौषधम् तदपि दुःखमतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम्। सोऽहम् प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंह विरिञ्च गीताः। अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालयहंससङ्गः। बालस्य नेह शरणम् पितरौ नृसिंह नार्तस्य चागदमुदन्मतिमज्जतोनौः। तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्ठस्तावद्विभोतनुभृताम् त्वदुपेक्षितानाम्। यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुतयस्त्वपरः परो वा। भावः करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलम् भवतः स्वरूपम्। मायामनःसृजति कर्ममयम् बलीयः कालेन चोदितगुणानुमतेन पुंसः। छन्दोमयम् यदजयार्पितषोडशारम् संसारचक्रमजकोतितरे त्वदन्यः।
सत्त्वम् हि नित्यविजितात्मगुणस्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वर षोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् दृष्टा मया दिवि विभोऽखिलधिष्ण्यपानाम् आयुश्रियो विभव इच्छति याञ्जनोऽयम् येऽस्मत्पितुः कुपितहास विजृम्भितभ्रू विस्फूर्जितेन लुलिता स तु ते निरस्तः तस्मादमूस्तनुभृतामहमाशिषोऽज्ञ आयुश्रियम् विभवमैन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानुरुविक्रमेण कालात्मनोपनयमाम् निजभृत्यपार्श्वम् कुत्राशिषः श्रुतिसुखा मृगतृष्णिरूपाः क्वेदम् कलेबरमशेषरुजाम् विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलम् मधुलवैः शमयन् दुरापैः क्वाहम् रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया यन्मेऽर्पितश्चिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिवते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवम् जनम् निपतितम् प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात्सुरर्षिणा भगवन् गृहीतः सोऽहम् कथम् नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्यऋषिवाक्यमृतम् विधातुम् खड्गम् प्रगृह्य यदवोचदसद्विधित्सुः त्वामीश्वरो मदपरोऽवतु कम् हरामि एकस्त्वमेव जगदेतदमुष्य यत्त्वम् आद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरम् निजमाययेदम् नानेव तैरवसितस्तदनुप्रविष्टः त्वम् वा इदम् सदसतीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियम् ह्यपार्था यद्यस्य जन्मनिधनम् स्थितिरीक्षणम् च तद्वैतदेव वसुकालवदिष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनि पीतनिद्रस्तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदम् निजकालशक्त्या सञ्चोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्यनन्तशयनात् विरमत्समाधेर्नाभेरभूत् स्वकणिकावटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानः त्वाम् बीजमात्मनि ततम् स्वबहिर्विचिन्त्य नाविन्ददप्तशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमुहोपलभेत बीजम् सत्त्वात्मयोनिरतिविस्मित आस्थितोऽब्जम् कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवातिसूक्ष्मम् भूतेन्द्रियाशयमये विततम् ददर्श एवम् सहस्रवदनाङ्घ्रिशिरः करोरुनासास्य कर्णनयनाभरणायुधाढ्यम्
मायामयम् सदुपलक्षितसन्निवेशम् दृष्ट्वा महापुरुषमापमुदम् विरिञ्चः तस्मै भवान् हयशिरस्तनुवम् च बिभ्रते वेदद्रुहावति बलौ मधुकैटभाख्यौ हत्वा न यच्छ्रुतिगणांस्तु रजस्तमश्च सत्त्वम् तव प्रियतमाम् तनुमामनन्ति इत्थम् नृतिर्यघृषिदेव झषावतारैः लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मम् महापुरुषपासि युगानुवृत्तम् छन्नः कलौ यदभवस्त्रियुगोऽथ सत्त्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधु तीव्रम् कामातुरम् हर्षशोकभयैषणार्तम् तस्मिन् कथम् तव गतिम् विमृशामि दीनः जिह्वैकतोऽच्युत विकर्षति मा वितृप्ता शिष्णोऽन्यतस्त्वगुदरम् श्रवणम् कुतश्चित् घ्राणोऽन्यतश्च फलदृक् च कर्मशक्तिर्बह्व्यः सपत्न्य इव गेहपतिम् लुनन्ति एवम् स्वकर्म पतितम् भव वैतरण्याम् अन्योन्यजन्ममरणाशनभीतभीतम् पश्यञ्जनम् स्वपरविग्रहवैरमैत्रम् हन्तेति पारचरपीपृहमूढमद्य कोऽन्वत्र तेऽखिलगुरो भगवन् प्रयास उत्तारणेऽस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रह आर्तबन्धो किम् तेन ते प्रियजनाननुसेवताम् नः नैवोद्विजे परदुरत्ययवैतरण्याः त्वद्वीर्यगायनमहामृतमग्नचित्तः शोचे ततो विमुखचेतस इन्द्रियार्थमाया सुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयस्व विमुक्तिकामा मौनम् चरन्ति विजने न परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एको नान्यम् त्वदस्य शरणम् भ्रमतोऽनुपश्ये यन्मैथुनादिगृहमेधिसुखम् हि तुच्छम् कण्डोयनेन करयोरिव दुःखदुःखम् तृप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजम् विषहेतधीरः मौनव्रतश्रुततपोऽध्ययनः स्वधर्मव्याख्यारहो जपसमाधय आपवर्ग्याः प्रायः परम् पुरुषते त्वजितेन्द्रियाणाम् वार्ता भवन्त्युत न वात्र तु दाम्भिकानाम् रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्ताः समक्षमुभयत्र विचिन्वते त्वाम् योगेन वह्निमिव दारुषुणान्यतः स्यात् त्वम् वायुरग्निरवनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयम् चिदनुग्रहश्च सर्वम् त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनो वचसा निरुक्तम् नैते गुणा न गुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् एवम् विमृश्य सुधियो विरमन्ति शब्दात् तत्तेऽर्हत्तमनमस्तुति कर्म पूजाः कर्मस्मृतिश्चरणयोः श्रवणम् कथायाम् संसेवया त्वयि विनेति षडङ्गया किम् भक्तिम् जनः परमहंस गतौ लभेत।